వెల్కమ్ టు ఈపీజీ పాఠశాల. ఈపీజీ పాఠశాలాం ప్రతి స్వాగతం వ్యాహరామి. మమ నామ రేమిల్ల వెంకటరామకృష్ణ శాస్త్రి. అహం హైదరాబాద్ విశ్వవిద్యాలయే ఆచార్యత్వేన కార్యం కరోమి. అద్య పంచమపత్రే లఘుశబ్దేంద్రశేఖరే ఆగమవిధీన్ అధికృత్య అధ్యాపయిష్యామి. अस्मिन् पाठे एते मुख्यांशाः वर्तन्ते. धुडागमः, तुगागमः, ngमुडागमः, संहिताधिकारः, तुगागमश्च. तत्र आदौ धुडागमः डस्य धुट् इति सूत्रं, डः सि धुट् इति पदच्छेदः, डः इति पंचम्यन्तं, तस्मादित्युत्तरस्य इति परिभाषया परस्य इति लभ्यते. सी इति सप्तम्यन्तम्, उभयनिर्देशे पंचमी निर्देशो बलीयान् इति न्यायेन सी इति सप्तम्यन्तं षष्ठ्यन्ततया विपरिणमते. हेमपरे वा इति सूत्रात् वा इत्यनुवर्तते, पदस्य इत्यनुवर्तते. तस्य वैयधिकरण्येन अन्वयः. एवञ्च डात्परस्य पदावयवस्य सस्य धुड् वा स्यात् इति सूत्रार्थः. अत्र धुडागमे उकारः उच्चारणार्थः, टकारः इत् टित्वात् आद्यन्तौ टकितौ इति परिभाषया परस्य सकारस्य आद्यवयवत्वेन धुडागमः भवति इति सूत्रार्थः. अस्य उदाहरणं षट्सन्तः. अत्र षट् सन्तः इति स्थिते धुडागमदृष्ट्या चर्त्वस्य असिद्धत्वात् अनेन सूत्रेण धुडागमे कृते षट् धु सन्तः इत्यवस्थायां खरिचा इति सूत्रेण धस्य चर्त्वे तकारे षड् तु सन्तः इति जाते पुनः डस्य चर्त्वे षट् तु सन्तः इति भवति. धुडागम अभावपक्षे षट्सन्तः इति रूपम्. अनन्तरं सूत्रं नश्च इति. नः च इति पदच्छेदः, नः इति पंचम्यन्तं पदं, पदस्य इत्यनुवृत्तं पंचम्यन्ततया विपरिणम्यते. पदात् इत्यर्थः. नः इति पदविशेषणं, तथा च येन विधिस्तदन्तस्य इति तदन्तविधिः. नकारान्तात् पदात् इत्यर्थः. तस्मादित्युत्तरस्य इति परिभाषया परस्य इति लभ्यते. सी इति सप्तम्यन्तं षष्ठ्यन्ततया विपरिणम्यते. हेमपरे वा इत्यतः वा इत्यनुवर्तते. एवञ्च नकारान्तात् पदात् परस्य सस्य धुड् वा स्यात् इति सूत्रार्थः. अस्य उदाहरणं संत्सः. अत्र वैयधिकरण्येन अन्वयः. अत्र नमो ह्रस्वादचि ngमुन्नित्यम् इति सूत्रस्थ भाष्यस्वारस्येन यथा तत्र पदावयवस्य ngमः परस्य इति वैयधिकरण्येन अन्वयः, तथा अत्रापि नकारात् परस्य पदावयवस्य सस्य धुड् वा स्यात् इत्यर्थो वाच्यः इति भावः. संत्सः इति उदाहरणं सन्सः इति स्थिते नश्च इति सूत्रेण धुडागमे सन् धु सः इति जाते चर्त्वे संसः इति रूपं सिद्ध्यति. अनन्तरं तुगागमः सितुक् इति सूत्रम्. अस्य अर्थः नश्च इति सूत्रात् नः इत्यनुवर्तते. तच्च पंचम्यन्तं षष्ठ्यन्ततया विपरिणम्यते शब्दाधिकाराश्रयणात्. पदस्य इत्यधिकृतं, नः इति पदविशेषणम्. एवञ्च नान्तस्य पदस्य इत्यर्थः. सी इति सप्तम्यन्तं हेमपरे वा इत्यतः वा इत्यनुवर्तते. एवञ्च नान्तस्य पदस्य शेपरे तुगागमः वा स्यात् इति सूत्रार्थः. अपदान्तस्य नस्य नश्चापदान्तस्य झलि इति अनुस्वारप्रवृत्त्या अनेन पदान्तस्य नस्य इति फलितार्थकथनं. नान्तस्य पदस्य इत्येव वक्तुमुचितम्. अलोञ्चस्य इति इष्टं सेत्स्यति. नाम नान्तस्य पदस्य
इत्युक्तौ अलोञ्चस्य इत्यनेन अन्त्यस्यैव तुगागमः सिद्ध्यति। अतः नान्तस्य पदस्य इति वक्तुमुचितमिति भावः। उदाहरणं सन् शम्भुः इति। सन् शम्भुः इति स्थिते अनेन विकल्पेन तुगागमे सन् तु शम्भुः इति जाते शश्छोटी इति सूत्रेण विकल्पेन शस्य छत्वे सन् तु शम्भुः इति जाते पुनः नकारस्य चुत्वे यकारे संय छम्भुः इति जाते झरोझरि सवर्णे इति विकल्पेन चकारलोपे संच्छम्भुः इति रूपं भवति इति एकं रूपम् आदिमम्। अनन्तरं चकारलोप अभावपक्षे संयच् छम्भुः इति द्वितीयं रूपं भवति। शस्य छत्वाभावे संयच् शम्भुः इति तृतीयं रूपं भवति। तुगागम अभावपक्षे संशम्भुः इति चतुर्थं रूपं भवति। इत्येवं रीत्या तुक् छत्व चलोपानां विकल्पनात् रूपचतुष्टयं भवति इति अवधेयम्। अत्र तुकः श्चुत्वे संच्छम्भुः इत्यवस्थायां चयोद्वितीयाश्चर्यपोष्करसादेरिति वाच्यम् इति चकारस्य द्वितीयादेशपक्षे संच्छम्भुः इति द्विचकारघटितं रूपमेकं भवति। किंच छत्वाभावपक्षे चयः द्वितीयादेशे संच्छम्भुः इति च एकं रूपं भवति। एवं रूपद्वय आधिक्येपि या श अनुस्वार विसर्गाणां द्वित्वविकल्पेन आधिक्येपि न क्षतिः। अनन्तरं ङमुडागमः। ङमो ह्रस्वादचि ङमुण्नित्यम्। अस्य सूत्रस्य अयमर्थः ङमः ह्रस्वात् अचि ङमुट् नित्यम् इति पदच्छेदः। ङमः इति पञ्चम्यन्तं पदं पदस्य इत्यधिकृतं तच्च षष्ठ्यन्तं सामानाधिकरण्यानुरोधात् पञ्चम्यन्ततया विपरिणमते। उभयनिर्देशे पंचमीनिर्देशो बलीयान् इति न्यायेन अचीति सप्तम्यन्तं षष्ठ्यन्ततया विपरिणम्यते। एवञ्च ह्रस्वात् परो यो ङम् तदन्तं यत्पदं तस्मात् परस्य अचः नित्यं ङमुडागमः स्यात् इति सूत्रार्थः फलति। अत्र ङम् इति प्रत्याहारः संज्ञायाञ्च कृतं टित्वं सामर्थ्यात् संज्ञभिः सम्बध्यते। तेन यथासंख्यं ङट् नुट् नुट् इत्यागमाः भवन्तीति बोध्यम्। अत्र षष्ठ्यन्तत्वकल्पनायां विशेषं वदति। अत्र ङम् स्वयं ह्रस्वादिति विशेषणसम्बन्धम् अनुभूय पदविशेषणत्वेन तदन्तपरः। अतः ह्रस्वात् परो यो ङम् तदन्तं यत्पदं तस्मात् इत्यर्थः लभ्यते। अचः इति षष्ठ्यन्तत्वेन वक्तव्ये अचि इति सप्तमी लाघवार्थः। लाघवस्य कथम् इति चेत् मयमुयो वो वा इति उत्तरसूत्रे अचीति सप्तम्यन्तस्य आवश्यकत्वेन विभक्तिद्वयस्य युगपत् उच्चारणस्य अशक्यत्वेन इहैव सप्तमीम् उच्चार्य षष्ठ्यन्तत्वकल्पने मात्रा लाघवमिति भावः। नाम अस्मिन् सूत्रे ङमो ह्रस्वादचि ङमुण्नित्यम् इत्यत्र अचि इति सप्तम्यन्तम् उक्तम्। उत्तरत्र अचि इति सप्तम्यन्तम् आवश्यकम्। अत्र अचः इति षष्ठ्यन्तम् आवश्यकम्। उभयस्यापि युगपदुच्चारणम् असम्भवम्। अतः लाघवार्थम् अत्रैव अचि इति उच्चार्य तस्य षष्ठ्यन्तत्वेन विपरिणामं क्रियते। उत्तरत्र अचि इति सप्तम्यन्तमेव सम्बध्यते। अत्र अचि इत्यत्र इकारः ह्रस्वः। अचो ङमुट् इत्युच्यते चेत् ओकारः दीर्घः। तत्र ह्रस्वापेक्षया दीर्घस्य गौरवं भवति। अतः लाघवम् अपेक्ष्य अचि इति सप्तम्यन्तत्वं
स्वीकृतं। नमः उत्तरस्य अचः इति तस्मिन् निर्दिष्टे पूर्वस्य इति सूत्रस्थ भाष्यात् सप्तम्याः षष्ठ्यन्तत्वप्रकल्पः। नाम अत्र अचः इति वस्तुतः अचि इति सप्तम्यन्तं वर्तते, तथापि अचः इति षष्ठ्यन्ततया परिणामः कृतः। तत्र च प्रमाणं तस्मिन् निर्दिष्टे पूर्वस्य इति सूत्रस्थ भाष्यमेव। किंच ङमन्तं यत्पदम् इति कथने किं प्रयोजनम् इति चेत् उच्यते। सूत्रे ङमः इत्यभावे ह्रस्वादचिङमुन्नित्यम् इत्येव स्यात्। तदानीं ह्रस्वात् परस्य अचः ङमुडागमः स्यात्। तदानीं किं भवति इति चेत् अनधातोः लटि प्रथमैकवचने अनिति इति रूपम्। अत्र अकारः ह्रस्वः युज्यते, ततः नकारः युज्यते, अतः नकारस्य ङमुडागमः प्रसज्येत। अतः अनितीत्यादौ ङमुड् माभूत् इत्यर्थं ङमन्तं यत्पदम् इत्युक्तम्। अन्नित्यस्य पदत्वाभावात् न दोषः। अत्र सिद्धान्तपक्षं वदति, भाष्ये तु विभक्तिव्यत्ययकल्पने गौरवात् पदावयवङमः परस्येति वैयधिकरण्यमेव उक्तम्। तथा सति दण्डिना इत्यत्र ङमुडागमः प्रसज्येत इति चेत् ऊञ्चपदे इत्यतः पदे इत्यनुवर्त्य अजादेः पदस्य ङमुड् इत्यर्थेन ङमुड् वार्यते। नाम ऊञ्चपदे इति सूत्रात् पदे इत्यनुवर्तते, तदानीम् अचिपदे इति भवति। यस्मिन् विधिस्तदादावल्ग्रहणे इति परिभाषया तदादिविधिर्भवति। अजादौ पदे इति पंचमी निर्देशस्य बलीयस्वात् षष्ठ्यन्तत्वं स्वीक्रियते। तथा च अजादेः पदस्य ङमुड् इत्यर्थः लभ्यते। अतः दण्डिना इत्यत्र अजादेः पदस्य इत्युक्तत्वात् तत्र ह्रस्वात् परस्य ना इत्यस्य अजादिपदत्वाभावात् ङमुडागमः वार्यते। एषः अर्थः पदस्य इत्यस्य आवृत्त्या एव सिद्ध्यति इति तु वक्तुं न शक्यते। पदस्य इत्यस्य आवृत्त्या तदर्थस्तु न लभ्यते। विशेषणविशेषयोः उभयोरपि सप्तम्यन्तत्वे एव तदादिविधिप्रवृत्तेः। अत्र सूत्रे पदस्य यद्यपि अधिक्रियते तस्य आवृत्त्या एषः अर्थः न लभ्यते। कुत इति चेत् विशेषणविशेषयोः उभयोरपि सप्तम्यन्तत्वम् आवश्यकम्। अतः ऊञ्चपदे इत्यतः पदे इत्यनुवर्त्य अत्र विद्यमानस्य अचीति पदस्य पदे इत्यनेन अन्वये तदादिविधिः लभ्यते। अतः एतदर्थमेव अचि इति सप्तमीनिर्देशः कृतः इति भाष्याशयः। यथा कथमपि पदे इत्यनुवृत्तिः अत्र आवश्यकी एव। कुत इति चेत् ङमन्तं यत्पदं तस्मात् इत्यर्थपक्षेपि परमदण्डिना इत्यत्र ङमुडागमवारणाय पदे इत्यनुवृत्तिः आवश्यकी एव। अंतर्वर्ति विभक्त्या दण्डिन् इत्यस्य पदत्वात् परमदण्डिना इत्यत्र परमश्चासौ दण्डी च परमदण्डी तेन परमदण्डिना। ङमन्तं यत्पदं परमदण्डिनिति पदं तस्मात् परस्य
नकारस्य ङमुडागमः भवति। अतः ङमुडागमवारणाय पदे इत्यनुवृत्तिः आवश्यकी एव। नन्वत्र उत्तरपदत्वे चापदादिविधौ प्रतिषेधः इति प्रत्ययलक्षणप्रतिषेधे न ङमुड् प्रसक्तिः इति चेत् न। माशकुम्भवापेन इत्यादौ पदव्यवायेपीति निषेधसिद्धये तस्य यत्र उत्तरपदस्य कार्यत्वं तत्रैव प्रवृत्तेः इत्यर्थस्वीकारात्। अतएव माशकुम्भवापेन इत्यत्र कुम्भशब्दस्य कार्यत्वाभावेन प्रत्ययलक्षणनिषेध अप्रवृत्त्या तस्य पदत्वात् पदव्यवायेपि इति नत्वनिषेधः सिद्ध्यति। तथा च परमदण्डिनौ इत्यत्र दण्डिन् शब्दस्य कार्यत्वाभावेन उत्तरपदत्वे चेति निषेध अप्रवृत्त्या प्रत्ययलक्षणेन दण्डिन्नित्यस्य पदत्वात् ततः परस्य अचः ङमुड् आपद्येत। अतः तद्वारणाय पदे इत्यनुवृत्तिः आवश्यकी एव। तथा च अजादेः पदस्य इति व्याख्यानात् अत्र नौ इत्यस्य वा औ इत्यस्य वा आ इत्यस्य वा अजादेः पदत्वाभावात् नकारविशिष्टस्य अजादि पदत्वाभावात् ङमुडागमः न भवति। ननु परमदण्डिना इत्यत्र ङमुड् वारणपरम् उत्तरपदत्वे चेति निषेधेन सिद्धम् इति प्रकृतसूत्रस्थं भाष्यं विरुध्येत इति चेत् उच्यते। तस्य एकदेशयुक्तित्वात् न दोषः। इकोयणचि इत्यत्र तु सौत्रत्वात् न ङमुटु। संहितायाः अविवक्षया न ङमुट् इति तु न युक्तं। तथा सति इकोयण् इत्यत्र हसिच इति उत्वमपि न स्यात्। तदर्थं तद्विवक्षायाः आवश्यकत्वात्। तत्र इकोयणचि इत्यत्र यण् अचि इत्यत्र णकारस्य ङमुडागमः प्राप्नोति। सः ङमुडागमः कथं न भवति इति चेत् सौत्रत्वात् इति वार्यते। अत्र संहितायाः अविवक्षया ङमुड् न भवति इति वक्तुं न शक्यते। कुत इति चेत् संहितायाः अविवक्षायां इकोयणचि इत्यत्र उत्वमपि न सिद्ध्यति। तदर्थं संहिताविवक्षायाः आवश्यकत्वात् संहितायाः अविवक्षया ङमुड् न भवति इति समाधानं वक्तुं न युक्तं। सौत्रत्वात् इत्येव वक्तव्यम्। अनन्तरं संहिताधिकारः परस्सन्निकर्षः संहिता इति सूत्रेण वर्णानाम् अतिशयितः सन्निधिः संहितासंज्ञः स्यात् इत्युक्तं। तत्र सान्निध्यस्य परिमितिः त्रोच्यते। संहिता च स्वारसिक अर्धमात्राकालव्यवायेन उच्चारणं। ततः अधिकम् अर्धमात्राकालेन उच्चारणे एतदधिकारोक्तकार्यव्यावृत्तये इदं सूत्रं। नाम संहितायाम् इत्यधिकारे उक्तानां सूत्राणां प्रवृत्तिः यत्र स्वारसिक अर्धमात्राकालव्यवायः तत्रैव इति निर्णयार्थम् इदं सूत्रमुक्तं। तदधिककालव्यये तु न साधुत्वं नापि बोधः इति वृद्धाः इति तेषां शास्त्रविषयतैव न भवति इति भावः। नाम स्वारसिक अर्धमात्राकाल तादृश अर्धमात्राकालव्यवायेन यत्र उच्चारणं तत्रैव संहिताधिकारस्थसूत्राणां प्रवृत्तिः। ततोपि अधिकतया
यदि व्यवायः स्यात् नाम अधिक अर्धमात्राकालव्यवायेन उच्चारणं स्यात् तत्र एतेषां सूत्राणां प्रवृत्तिरेव न भवति। तादृश शब्दानां साधुत्वमपि न भवति, किञ्चित् तत्र अर्थबोधोऽपि न भवति, तेषां शास्त्रविषयतैव न भवति इति भावः। अनन्तरं संहिताधिकारे उक्तः तुगागमः, तद्विधानसूत्रं छे च इति, ह्रस्वस्य पिति कृति तुक् इति सूत्रात् ह्रस्वस्येति तुगिति च अनुवर्तते। ह्रस्वस्य छे परे तुगागमः स्यात् इति सूत्रार्थः। उदाहरणं स्वच्छाया शिवच्छाया, अत्र स्वच्छाया इति स्थिते अनेन सूत्रेण तुगागमे स्वतु छाया इति जाते श्चुनाश्चुः इति सूत्रेण श्चुत्वस्य असिद्धत्वात् जलां जशोन्ते इति जस्त्वेन दकारे, ततः खरिचा इति चर्त्वस्य असिद्धत्वात् चुत्वेन जकारे, तस्य चिर्त्वेन चकारे स्वच्छाया इति रूपं। चुत्वस्य असिद्धत्वात् चोह्कुः इति कुत्वन्न भवति। एवञ्च शिवच्छाया इति रूपं भवति। अत्र छे इत्यत्र अकारः उच्चारणार्थः, तेन अच्छिन्नम् इत्यत्र छकारोपरि इकारेपि तुक् सिद्ध्यति। नाम छे इत्यत्र सप्तमी विभक्तिः, छ इति अकारान्तस्य सप्तमी एकवचने छे इति भवति। अतः अकारसहितस्य छशब्दस्य ग्रहणे अच्छिन्नम् इत्यत्र छकारोत्तरम् इकारः वर्तते इति कृत्वा तत्र तुगागमः न प्रवर्तते। अतः अत्र छकारोपरि अकारः केवल उच्चारणार्थः, अतः छकारे परे तुगागमः स्यात् इत्येव अर्थः। अत एव अच्छिन्नम् इत्यत्र तुगागमसिद्धिः। किञ्च अत्र स्वशब्दे उपपदे क्ष्यतेः के स्वच्छशब्दो निर्मले रूढः, एवं नैपूर्वात् छादयतेः डे अच्छशब्दः इति पदान्तत्वं बोध्यम्। अतः जलां जशोन्ते इति जस्त्वसिद्धिः। तत्र स्वच्छः अच्छः इति शब्दद्वयं वर्तते। तत्र स्वच्छः इति शब्दः निर्मले रूढः। अत्र स्वशब्दे उपपदे क्ष्यतेः कप्रत्यये छ इति भवति, स्वच्छ। अतः छ इत्यस्य पदत्वात् तुगागमः स्वच्छः इति रूपम्। एवमेव नैपूर्वात् छादयतेः डप्रत्यये अच्छशब्दः व्युत्पन्नः। अतः अत्रापि आ इत्यस्य पदत्वं छ इत्यस्यापि पदत्वं वर्तते। पूर्वं यथा स्वशब्दस्य पदत्वं छ इत्यस्यापि पदत्वम्। अतः झलां जशोन्ते, अत्र पदान्ते झलां जशस्युः इति पदान्तस्य जलः जस्त्वविधानम्। अत्र तुगागमस्य स्व आ इत्यनयोः अवयवत्वम्। अतः पदान्तत्वाभावे जस्त्वं न सिद्ध्यति। स्वत् इत्यस्य पदत्वे तकारस्य पदान्तत्वात् जस्त्वं भवति। एवम् अत् इत्यत्र अतिच्यस्य पदत्वे पदान्तत्वात् तकारस्य जस्त्वम् अनन्तरं चत्वं च सिद्ध्यति। अनन्तरं सूत्रम् आङ्माङ्गोश्च। छे च इत्यतः छे इत्यनुवर्तते, ह्रस्वस्य पिति कृति तुक् इत्यतः तुगिच् अनुवर्तते। एवञ्च आङ्माङ्गोः छे परे तुगागमः स्यात् इत्यर्थः। पदान्ताद्वा
इति सूत्रेण विहितस्य वैकल्पिकतुकः अयम् अपवादः। उदाहरणम् आच्छादयति। आङ्पूर्वात् छिदिधातोः लटि आच्छादयति इति रूपम्। अत्र आच्छादयति इति स्थिते अनेन तुगागमे आच्छादयति इति रूपं भवति। अत्रापि आ इत्यस्य पदत्वात् तकारस्य जस्त्वे अनन्तरं चर्त्वे आच्छादयति इति रूपम्। एवं छिदिर्धातोः लङि माङ् योगे अडागमाभावे मा छिदत् इत्यवस्थायाम् अनेन सूत्रेण तुगागमे मा छिदत् इति रूपम्। अत्र आङ् साहचर्यात् माङ् अपि अव्ययमेव गृह्यते। अनन्तरं सूत्रं दीर्घात् इति। छेचा इत्यतः छे इत्यनु वर्तते। ह्रस्वस्य पिति कृति तुक् इत्यतः तुक् इत्यनु वर्तते। अत्र दीर्घात् इत्यत्र षष्ठ्यर्थे पञ्चमी। एवञ्च छे परे दीर्घस्य तुगागमः स्यात् इत्यर्थः। पदान्ताद्वा इति वक्ष्यमाणत्वात् अपदान्तविषयमेतत् सूत्रम्। अत्र सेनासुरा छाया शाला निशानाम् इति ज्ञापकात् व्याख्यानाद्वा पञ्चम्याः षष्ठ्यर्थकल्पना। तत्र सेनासुरा छाया इत्यत्र सुरा इत्यत्र आकारादनन्तरं तुगागमः दृश्यते। अतः अस्मात् ज्ञापकात् दीर्घस्य तुगागमः सूत्रे दीर्घात् इति पञ्चम्यन्तं वर्तते। तथापि तस्य षष्ठ्यर्थत्वेन प्रयोगः इति विज्ञेयम्। अथवा व्याख्यानाद्वा पञ्चम्याः षष्ठ्यर्थकल्पना कर्तव्या। ननु दीर्घादित्यस्य अपदान्तविषयत्वात् पदान्तविषये प्रकृतलक्षणे पदान्ताद्वा इति तुको वैकल्पिकत्वात् नैतद् ज्ञापकम् इति चेत् उक्तं व्याख्यानादिति। अतः व्याख्यानात् विशेष प्रतिपत्तिः न हि संदेहाद् अलक्षणम् इति परिभाषा युज्यते। अतः अत्र व्याख्यानात् दीर्घात् इति पञ्चम्यन्तस्य षष्ठ्यर्थत्वं स्वीक्रियते। अनन्तरं सूत्रं पदान्ताद्वा इति। पदान्तात् वा इति छेदः दीर्घादित्यनु वर्तते। छेचा इत्यतः छे इत्यनु वर्तते। ह्रस्वस्य पिति कृति तुक् इत्यतः तुक् इत्यनु वर्तते। अत्रापि षष्ठ्यर्थे पञ्चमी। एवञ्च पदान्तस्य दीर्घस्य छे परे तुगागमः वा स्यात् इति सूत्रार्थः। उदाहरणं लक्ष्मी छाया। लक्ष्मी छाया इति स्थिते अनेन सूत्रेण तुगागमे जिस्त्वे चिर्त्वे च लक्ष्मी छाया इति रूपं। तुगागम अभावपक्षे लक्ष्मी छाया इति रूपं भवति। अत्र केचन विशेषांशाः सन्ति। दीर्घात् पदान्ताद्वा इति संहितापाठे योगविभागः एवोङि सूत्रे भाष्ये स्पष्टः। दीर्घान्तस्य पदस्य इत्यर्थेनैव अलोञ्चस्येति सिद्धे अन्तग्रहणं पदान्तविधित्वम् अस्य न पदविधित्वम् इति बोधनद्वारा समर्थपरिभाषा अनुपस्थित्यर्थं। तेन असामर्थ्येपि अस्य प्रवृत्तिरिति समर्थसूत्रे कैयटः। असामर्थ्येपि इदं सूत्रं प्रवर्तते तत्र भाष्योक्तप्रामाण्येन एवं कैयटवाक्यप्रामाण्येन च। अतः तिष्ठतु कुमारी छत्रं मैत्रस्य इत्यत्र कुमारी छत्रशब्दयोः अन्वय अभावात् सामर्थ्यं नास्ति। सामर्थ्य अभावेपि दीर्घात् छेपरे तुगागमः स्यादेव इति असामर्थ्येपि अनेन वैकल्पिक तुगागम सिद्ध्यर्थं दीर्घात् पदान्ताद्वा इति
संहितापाठे योगविभागः कृतः इति अवगन्तव्यम्। एवञ्च अस्मिन् पाठे धुडागमः, तुगागमः, एवं संहिताधिकारे तुगागमः इत्येते अंशाः विस्तरेण उक्ताः। तत्र प्राधान्यतया सप्तम्यन्तस्थले उभयनिर्देशे पञ्चमीनिर्देशो बलीयान् इति न्यायेन पञ्चमीनिर्देशस्य बलीयत्वात् सप्तम्यन्तस्य षष्ठ्यन्ततया विपरिणामः कृतः। एवं ngमोहरस्वाय च ngमुन्नित्यम् इति सूत्रे ऊचपदे इत्यतः पदे इत्यनुवर्च्य अजादेः पदस्य ngमुडागम विधानात् अनिति इत्यत्र एवं परमदण्डिना इत्यत्र च ngमुडागमः वारितः। अनन्तरं संहितायाम् इत्यधिकारे स्वारसिक अर्धमात्रा व्यवायेन यत्र उच्चारणं तत्रैव संहिताधिकारसूत्राणां प्रवृत्तिः इति बोधितम्। एवं रीत्या अस्मिन् पाठे आगमविधीन् अधिकृत्य अस्माभिः ज्ञातः।